श्रीगणेशाय नमः। वंशी विभूषितकरानवनीर्दाभात् पीताम्बरादरुणबिम्बफलाधरोष्ठात् पूर्णेन्दुसुन्दरमुखादरविन्दुनेत्रात् कृष्णात् परं किमपि तत्त्वमहं न जाने। कृष्णात् परं किमपि तत्त्वमहं न जाने। मैं वेंकटेश शर्मा, सहायक प्राध्यापक, गुरुकुल संस्कृत महाविद्यालय, बैरगनिया, सीतामढ़ी। आज की ऑनलाइन कक्षा में शास्त्री सामान्य एवं शास्त्री प्रतिष्ठा तृतीय वर्ष के तृतीय खंड के विद्यार्थियों का हार्दिक अभिनंदन करता हूं। आज की कक्षा अनिवार्य प्रथम पत्र की है। आज हम लोग संस्कृत साहित्य का इतिहास से महाकवि विशाखदत्त के बारे में पढ़ेंगे। उनकी रचनाओं का साहित्यिक अध्ययन एवं कौन कौन उनकी रचनाएं हैं तथा उनकी ऐतिहासिक पृष्ठभूमि आदि के बारे में हम लोग जानेंगे। साहित्यिक परिचयः। संस्कृतस्य निखिलेभ्यः नाटककारेभ्यः भिन्नो अयं विशाखदत्तनामा नाट्यकारः, यः कूटनीतिं राजनीतिं च आश्रित्य नाटकं निर्मितवान्। कवेः राजवंशसम्भवात् राजनीतिषु पक्षपातो दृश्यते। विशाखदत्तस्य पितामहः श्रीवेङ्कटेश्वरदत्तः वत्सराजाभिधस्य देशस्य सामन्तराजा आसीत्। पिता च अस्य भास्करदत्तः महाराणा इत्युपाधिना अलङ्कृत आसीत्। विशाखदत्तः कौटिल्यार्थशास्त्रस्य शुकनीतिशास्त्रस्य च प्रकाण्ड विद्वान् आसीत्। ज्योतिः, दर्शन, न्याय शास्त्रेषु च अस्य नैपुण्यं दृश्यते। वैदिक धर्मावलंबी विशाखदत्तः बौद्धधर्ममपि अति आदरेण समवलोकयति स्म। अस्यैतानि नाटकानि प्राप्यन्ते यत् प्रथमं मुद्राराक्षसं, द्वितीयं देवीचन्द्रगुप्तं, तृतीयं अभिसारितवंचिकम् आदि। स्थितिकालः। विशाखदत्तस्य स्थितिकालविषये विविधानि मतानि सन्ति। डॉक्टर जायसवाल महोदयः अस्य स्थितिकालं चतुर्थशताब्दी समीपे मन्यते। केचित् समालोचकाः षष्ठ्यां शताब्द्याम् अस्य समयं मन्यन्ते। चतुर्थशताब्द्यां 90 वर्ष ईशाप शताब्द्यां श्रीवराहमिहिरः बृहत्संहितायाम् अस्योल्लेखं करोति। अतः वराहमिहिरात् पूर्व पंचम शताब्द्यां विशाखदत्तस्य समयः स्वीकार्य इति न्यायसंगतं प्रतिभाति। अस्य कृतिषु मुद्राराक्षसं महनीयं नाटकं विद्यते। पात्राणां चरित्रचित्रणबलेन कथितुं शक्यते यत् सफलमिदं नाटकं यत्र विशाखदत्तस्य भाषा, भावशैली, कवित्वशक्तिः एतद् द्वयमपि कवेः वैशिष्ट्यं तनोति। वस्तुतः अस्य नाटके न हि कालिदास सदृशं कल्पना भाव चांचल्यम न वा
भवभूतिरिव हृदय विदारक करुणधारा कुत्रापि प्रवहति। न च भट्टनायक सदृशं सैनिकानां प्राणान् प्रणयितुः निमन्त्रणं विलोक्यते। विशाखदत्तस्य नाटकेऽपि युद्धं भवति, परमत्र द्वयोः राजनीतिज्ञयोः बुद्धिवैभवास्त्रेण समरं भवति, नास्त्रेण। मुद्राराक्षसे चाणक्यस्य राक्षसौ निजकूटनीत्यां विलक्षणं राजनीतिकयुद्धं संदर्श्य दर्शकान् मोहयतः। अत्र तु विनैवास्त्रं शत्रुजयो भवति। अतः मुद्राराक्षसं संस्कृतनाटकेषु निःसन्देहम् अद्वितीयं नाटकम् इति निश्चप्रचम्। नाट्यकलायाः समीक्षा। संस्कृतसाहित्ये मुद्राराक्षसं नाम नाटकम् अनेकाभिः दृष्टिभिः अद्वितीया कृतिरिति नात्र संशयः। संस्कृतस्य सर्वाणि नाटकानि प्रणयगाथाश्रयीभूतानि विद्यन्ते, परम् अस्मिन् नाटके प्रणयगाथायाः नितान्तम् अभावम्। नाटके नायिका प्रायो भवत्येव, परम् अत्र नायिकायाः नामानि न श्रूयते। नाटकस्य वातावरणं ललितं मनोहरं च कर्तुं विदूषकः सर्वत्रापि नाटके सन्निवेश्यते, परन्तु मुद्राराक्षसे विदूषकः अस्यापि नितराम् अभावः। वस्तुतः नाटकमिदम् आद्यन्तं यावत् ओजस्वितायाः पौरुषस्य चोपरि आधारीभूतम् अस्ति। यद्यपि महाकविभासस्य प्रतिज्ञायौगन्धरायणं कूटनीत्याधारीभूतं नाटकं विद्यते, परम् अस्मिन् मुद्राराक्षसे या ओजस्विता दरीदृश्यते न सा प्रतिज्ञायौगन्धरायणे। संस्कृतसाहित्ये निस्सन्देहं वीररसस्य सफलं वेणीसंहारं नाटकमस्ति, परन्तु अनेनापि मुद्राराक्षसस्य तुलना कर्तुं न शक्यते। यतो हि वेणीसंहारनाटके युद्धभीषणता नाटकस्य वातावरणं नितरां भयावहं करोति। स्थाने स्थाने सैनिकानाम् अन्योन्यसंघटने नाटकस्य वातावरणं सर्वदैव खटखटायते। अतः ऐतिहासिक राजनैतिक कथाभूतं वीररसपूर्णम् अपि वेणीसंहारनाटकं मुद्राराक्षसस्य न तुलाम् उपयाति। मुद्राराक्षसेऽपि युद्धं तु भवति, परम् अत्र सैनिकानां युद्धं न भवति। द्वयोः राजनीतिज्ञयोः राजनीतिसमराङ्गणे कूटबुद्ध्यस्त्रेण समरं भवति, नास्त्रेण। खड्गेन धनुषापि वा। चन्द्रगुप्तस्य कथनम् इदं विनैव युद्धादार्येण जितं दुर्जयं परबलमिति युक्तियुक्तं प्रतिभाति। अतः मुद्राराक्षसं नाटकं साहित्ये अद्वितीया कृतिरिति कथने नातिशयोक्तिः। मुद्राराक्षसे विशाखदत्तस्य शैली पुरुषार्थपूर्णास्ति। मुख्यो रसः वीरः। कविः तावदेवालङ्कारं पद्ये प्रयुक्तवान्। भावदस्ति
भाव प्रकाशने आवश्यकः पात्रानुरूपं भावनिरूपणं तथा भाषा प्रयोगश्च दृश्यते। तृतीयांके सरदर्थोः वर्णनं नितान्तं प्रभावपूर्ण विद्यते। कवि विशाखदत्तः नाटकं वीररसपूर्णं तथा औजपूर्णं च कर्तुं यथाशक्तिः सत्प्रयत्नो दृश्यते सफलं चाभूत्। पात्राणां चरित्रचित्रणेऽपि कविप्रतिभा सर्वातिशायिनी। भाषाभावयोः शैलीपात्रचरित्रचित्रणयोः कवित्वशक्तेश्च सम्यक्ताया कृतायां समालोचनायां मुद्राराक्षस विशाखदत्तस्य निखिलेऽस्मिन् संस्कृतसाहित्ये सफलम् अद्वितीयम् ऐतिहासिकं नाटकमिति निश्चप्रचमेवेति। धन्यवाद।